गणेशाष्टकं श्रीगणेशाय नमः। श्रीगणेशप्रार्थना। लम्बोदराय शिवपुत्र गणेश्वराय बुद्धिप्रदाय भवदुःखविनाशनाकाय त्रैलोक्यपूज्य परमाद्भुतकारणाय विघ्नान्तकाय सुखदाय नमो नमस्ते। श्री सरस्वती प्रार्थना। वंदे श्री जगदंबिकां सरस्वतीं वंदे जगद्रूपिणीं वंदे पुस्तकधारिणीं च परमां वेदान्तसारांशकं वंदे ब्रह्मस्वरूपिणीं च विमलां वंदे जगन्मातरं वंदे दुःखविनाशिनीं भगवतीं चैतन्यरूपां पराम्। अथ श्री गणेशाष्टकम्। अजं निर्मलं निर्गुणं ज्ञानरूपं निराकार संसारसारं परेशं जगन्मङ्गलं विश्ववन्दं पवित्रं प्रभुं सिद्धिं तं गणेशं नमामि। प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकन्दं निरीहं प्रभुं सिद्धिदं तं गणेशं नमामि। गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशं सदा मङ्गलं पार्वती पुत्रमेकं प्रभुं सिद्धिदं तं गणेशं नमामि। सदूर्वादलं कुङ्कुमं रक्तपुरुषं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदा धारकं ज्ञानमूर्तिं ह्यखण्डं प्रभुं सिद्धिदं तं गणेशं नमामि। सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्वरूपं सुगम्यं सुसिद्धं मुनीशं महेशस्य पुत्रं प्रभुं सिद्धिदं तं गणेशं नमामि। सदा ध्यायामना गणेशच्युदेवाः तथा प्रार्थयन्तश्च वेदा गणेशं गणेशाश्रये सन्ति जीवाः समस्ता प्रभुं सिद्धिदं तं गणेशं नमामि। प्रभुं धर्मकामार्थं मोक्षप्रदं तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामात्रप्रदं च प्रभुं सिद्धिदं तं गणेशं नमामि। अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन् सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु ह्यनन्त प्रभुं सिद्धिदं तं गणेशं नमामि। प्रातःकाले शुचिर्भूत्वा ये पठन्ति नराः सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् इति गायत्री स्वरूप ब्रह्मचारी विरचितं श्रीगणेशाष्टकं सम्पूर्णम्।